वेदोपाख्य सर्व पाप हरो हरि सर्व दुःख हरो हरि सर्व दुःख हरो हरि ओम विष्णु ओमस्य श्री लक्ष्मी वसति सर्वदा भुवस्वः ओम ओम तस्यै नमस्तस्यै नमस्तस्यै नमो नमः। ओम विष्णु ओम देवी प्रपन्नाति हरे प्रसीद प्रसीद मात जगत अखिलस्य प्रसीद विश्व स्वरिपाहि विश्व करोतु कल्याण आरोग्यं सुख संपद शत्रुबुद्धि विनाशाय दीपं ज्योतिर्नमो नमः। ओम दीपं ज्योति परं ब्रह्म दीपं ज्योति जनार्दन दीपं ज्योति हरते पाप पूजा दीप नमस्तु ते। ओम भूर्भुवः वरुणदेवता गन्धं पुष्पाणि प्रत्याचमनीयं सदा तदुपरि मत्स्य मुद्रा प्रदर्श्य अंकुश मुद्रा प्रदर्श्य ओम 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 अष्टवार जपे किञ्चित् जलोद्धृत्यं सन्नो देवीरभीष्टयो आपवन्धुवितय सञ्जोरवि सबन्धुनः गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कुरु क्षेत्रया गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि ओम अर्घ्यकरसंस्कारकाले भवन्त्य। ॐ भूर्भुवः जलरूपाय विद्महे मीनरूपाय धीमहि तन्नो जल प्रचोदयात्। ॐ नमो नारायणे विद्महे भगवती च धीमहि तन्नो देवी प्रचोदयात्। ॐ नमो नारायणे च विद्महे भगवती च धीमहि तन्नो देवी प्रचोदयात्। ॐ नमो नारायणे विद्महे भगवती च धीमहि तन्नो देवी प्रचोदयात्। भूर्भुवः स्वः ॐ ह्रीं मा मङ्गलाय नमः। मा मङ्गलादेवी मा बाह्यामि अत्रागच्छ यागच्छ यतिष्ठं पूजाध्वानावाहनादिसमुद्रावाहन संस्थापन सन्निधान सन्निधन सकलीकरण हृदयाय नमः शिरसे स्वाहा। शिखाय वैशर्कवचाय ॐ नेत्राभ्यं वैषटस्त्राय फटवगुण्ठन धनमुद्रा अमृतिकरण महामुद्रा परमीकरणानि दर्शयतो मां ह्रीं रं जं रं लं बं सं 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 हं लं क्यं सं प्राणय।